नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं संस्कृत भाषा कथं वैज्ञानिकी भाषा भवति तद्विषये आलोचनां करिष्यामः। तर्हि एतस्य विषयस्य शीर्षकस्य नाम भवति संस्कृत भाषा वैज्ञानिकी भाषा। तर्हि आयान्तु विषयारम्भं कुर्मः। भारतदेशे अनेकाः भाषाः सन्ति। तासु सर्वासु भाषासु संस्कृत भाषा आद्या सर्वप्राचीना च भाषा भवति। परन्तु इयं भाषा एका वैज्ञानिकी भाषा भवति इति सर्वे केवलं मुखे वदन्ति। कस्मात् कारणात् सा संस्कृत भाषा वैज्ञानिकी भाषा भवति तन्न वदन्ति। अस्मात् तद्विषये कानिचन प्रमाणानि अत्र मया उपस्थाप्यन्ते। नंबर 1, उपसर्ग कारणात् संस्कृत वाङ्मये 22 उपसर्गाः वर्तन्ते। यदि धातोः प्रागेव तानेव उपसर्गान् व्यवहरामः तर्हि तद्धातोः अर्थोऽपि परिवर्तते। यथा प्रहारः, हारः, संहारः, विहारः, परिहारः इति। अस्मादुच्यते उपसर्गेण धात्वर्थः बलादन्यत्र नीयते। प्रहार हार संहार विहार परिहारवत्। अत्र केवलं हृहरणे इति धातुः भवति। परन्तु उपसर्गयोगात् तदर्थः भिन्न भिन्न रूपेण परिवर्तते। तस्मादियं संस्कृत भाषा अर्थ परिवर्तन कारणाद् वैज्ञानिकी भाषा भवति। नंबर 2, शब्द परिपूर्ण कारणात् अनेके शब्दाः सन्ति अस्माकं संस्कृत कोशादिषु। विभिन्न विषयमाश्रित्य नैके शब्दाः दरीदृश्यन्ते। यथा स्त्री अर्थे उच्यते अमरकोशे सुंदरी रमणी रामा। परन्तु अन्य वाङ्मये एतादृशाः प्रचुर शब्दाः नोपलभ्यन्ते। तस्मादियं समृद्ध भाषा संस्कृत भाषा शब्द प्राचुर्यत्वाद् वैज्ञानिकी भाषा भवति। नंबर 3, वर्णमाला परिपूर्ण कारणात् संस्कृत वाङ्मये 12 स्वरवर्णाः सन्ति तथा 40 व्यञ्जनवर्णाः भवन्ति। सर्वमाहत्य 52 वर्णमालाः संस्कृत भाषायां विद्योतन्ते। अपि च व्यञ्जनवर्णे केचन स्पर्शवर्णाः, केचन उष्णवर्णाः, केचिद् अयोगवाह वर्णाः अपि
परिदृश्यन्ते तस्मादियं भाषा वर्णमाला परिपूर्णत्वाद् वैज्ञानिकी भाषा भवति। नंबर 4 वचन कारणात् संस्कृत भाषायां त्रीणि वचनानि संलक्ष्यन्ते यथा एकवचनं द्विवचनं बहुवचनमिति। यत्र एकस्य ग्रहणं भवति तत्र एकवचनस्य प्रयोगाः विधातव्याः। यत्र द्वौ भवताः तत्र द्वयोः ग्रहणं कर्तव्यम्। यत्र अनेके भवन्ति तत्र बहुवचनस्य व्यवहाराः करणीयाः। एतान्येव त्रीणि वचनानि केवलं संस्कृत वाङ्मये समवलोक्यन्ते। अन्य भाषासु केवलम् एकवचन बहुवचने द्वे वचने एव दृश्येते परंत्वत्र द्विवचनस्य व्यवहाराः क्रियते। तस्मादियं स्वतंत्र वचन कारणाद् वैज्ञानिकी भाषा भवति। नंबर 5 प्रत्यय कारणात् संस्कृत व्याकरणे शताधिकाः प्रत्ययाः परिवर्तन्ते यथा कृत् प्रत्ययाः तद्धित प्रत्ययाः सुप् प्रत्ययाः तिङ् प्रत्ययाः यङ् प्रत्ययाः यङ् लुगन्त प्रत्ययाः नामधातु प्रत्ययाः अपत्यार्थक प्रत्ययाः रक्ताद्यर्थक प्रत्ययाः सलन्त प्रत्ययाः निजन्त प्रत्ययाः इत्यादयः प्रत्ययाः दरीदृश्यन्ते। अतः अनेक प्रत्यय परिपूर्णत्वाद् वैज्ञानिकी भाषा संस्कृत भाषा अपि भवति। नंबर 6 अधिकार्थ कारणात् एकस्मिन् लघु श्लोके अनेकार्थाः संक्षिप्तेन जायन्ते यथा करारविन्देन पदारविन्दम्। अत्र करशब्दस्य अनेकार्थाः भवन्ति यथा कराः इत्युक्ते हस्ताः, कराः इत्युक्ते किरणाः, कराः इत्युक्ते शुण्डाः। परंत्वत्र करपदेन केवलं हस्तस्यैव ग्रहणं भवति। अतः अधिकार्थ कारणाद् वैज्ञानिकी भाषा संस्कृत भाषा भवति। अद्य एतावत् पर्यन्तं संस्कृत भाषा वैज्ञानिकी भाषा भवति इति प्रथमभागस्य विषये आलोचनां वयं कृतवन्तः। श्वः द्वितीयभागस्य विषये आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।